ॐ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूतागिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पतेन वाचामलं श्रीरस्तवैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। गतकक्षायाम् अस्माभिः किं किं दृष्टं चेत् ऋलृक् इति सूत्रे लृवर्णस्य किमपि प्रयोजनं नास्ति। लृवर्णस्य ऋलृक् इति सूत्रे द्वितीयस्य लृवर्णस्य पाठेन तस्य अचितसम्पादनं वा अजाश्रयाणि कार्याणि च यद् प्रयोजनरूपेण भवद्भिः निरूप्यते तत् अप्रयोजनमेव। तस्य किमपि विशेषं प्रयोजनं विशेषरूपेण प्रयोजनं तस्य लृवर्णस्य उपदेशेन किमपि नास्ति। अतः लृवर्णस्य प्रयोजनं मास्तु इति पूर्वं निरूपितम्। इदानीं लृवर्णस्य उपदेशस्य प्रयोजनम् अस्ति इत्युक्त्वा तस्य लृवर्णस्य प्रयोजनं साधयन्ति। इदानीं कथं पूर्वमाक्षेपः कथमासीत्? लृ इति वर्णः तावत् कृपुसामर्थ्ये इति धातोः योऽयं ऋकारः वर्तते, तस्य ऋकारस्य स्थाने लृवर्णस्य अथवा लत्वस्य रेफश्रुतेः लत्वश्रुतिर्भवति। कृपोरोलः इति सूत्रात् लत्वश्रुतिर्भवति। तदनन्तरं लृ इति भवति। तस्य लृ इति वर्णस्य अजाश्रयाणि कार्याणि यानि सन्ति तानि सर्वाण्यपि सिद्धकाण्डे नास्ति, असिद्धकाण्डे नाम सिद्धकाण्डे वर्तते। कृपोरोलः इति सूत्रं तावत् असिद्धे काण्डे वर्तते। अतः पूर्वत्र सिद्धम् इति बलात् असिद्धं भवति तत् लवर्णोपदेशः अथवा लत्वश्रुतिः। कृपोरोलः इति सूत्रात् योऽयं लत्वश्रुतिर्भवति, सा या लत्वश्रुतिर्भवति, सा लत्वश्रुतिः अच्कार्या विषये तावत् असिद्धं भवति इति कृत्वा, सिद्धा भवति इति कृत्वा इष्टसिद्धिर्भव तावत् ऋ इति रूपेणैव सिद्ध्यति सर्वम्। अतः नापेक्षितमिदं सर्वम् इति कृत्वा पूर्वम् उपन्यस्तम्। इदानीं कृपोरोलः इति सूत्रस्य अनन्तरमपि अच्कार्याणि सन्ति। तानि निरूप्य लृवर्णस्य उपदेशस्य प्रयोजनम् अन्वाख्यायते। तत् कथं निरूपयन्ति, कथं वा लृवर्णस्य उपदेशस्य सार्थक्यं वर्णयन्ति इति एतत् सर्वम् अस्मिन् दिने पश्यामः। भवतु वा? दृश्यते वा? आं महोदय, दृश्यते। दृश्यते। अस्तु। लृकारोपदेशसाधिका वृत्तिः। लत्वविधानानि यानि पराणि अच्कार्याणि तानि लृकारे यथा स्युः इति लृकारोपदेशः क्रियते इत्यर्थः। लत्वविधानानि यानि पराणि अच्कार्याणि सन्ति तानि लृकारे यथा स्युः इति। कानि पुनः तानि कार्याणि यानि लत्वविधानानि कार्याणि। लत्वविधानानि इत्युक्ते कृपोरोलः इति सूत्रं यदस्ति तत् लत्वं शास्ति। कृप इति धातोः रेफश्रुतेः लत्वश्रुतिर्विधीयते तेन सूत्रेण। अतः लत्वविधानं करोति तत् सूत्रं। तद् लत्वविधानशास्त्रं यदस्ति कृपोरोलः इति, तस्मात् परं कृपोरोलः इति सूत्रात् परं यत् कार्यं भवति तत् सर्वं सिद्धं भवति खलु कृपोरोलः इति सूत्रस्य कृते। तत्र विद्यमानं यद् अच्कार्यं वर्तते तदर्थम् अत्र लृकारोपदेशः कर्तव्यः। तत्र लृ इति सिद्धं भवति। लृ इति सिद्धस्य लृकारस्य अच्त्वं यदि न स्यात् तर्हि अजाश्रयं कार्यं तत्र सिद्धे काण्डेऽपि नैव स्यात्। अतः लृकारोपदेशः करणीयः इति कृत्वा इदानीं निरूपयन्ति। तानि कार्याणि कानि इति आदौ प्रश्नः। प्लुतः, स्वरितः, द्विर्वचनम्। कृपोरोलः इति सूत्रस्य अनन्तरम् एतानि कार्याणि अष्टाध्यायी सूत्रेषु यदि अष्टाध्यायी ग्रन्थं पश्यन्ति तर्हि एतानि कार्याणि प्लुतविधायकं शास्त्रं
अथवा स्वरितविधायकं शास्त्रम् अथवा द्विर्वचनविधायकं च शास्त्रम् यदस्ति एतानि सर्वाण्यपि शास्त्राणि असिद्धे अपि असिद्धे पूर्वत्रासिद्धम् इत्यस्मिन् प्रकरणे वर्तन्ते पूर्वत्रासिद्धप्रकरणे परन्तु तत्र कृपोरोलः इति सूत्रस्य अनन्तरं विद्यन्ते तानि शास्त्राणि अतः तत्र लत्वस्य सिद्धत्वात् तत्र लृ इति वर्णस्य अचित्वं यथा स्यात् तस्य अचित्वसिद्धये तादृशस्य लृकारस्य अचित्वसिद्धये अत्र लृक् इति सूत्रे लृ वर्णस्यापि उपदेशः करणीयः इति तर्हि तस्य उदाहरणं किं प्लुतस्य उदाहरणं प्रदर्शयन्ति क्लृप्तशिखः इति क्लृप्तशिखः इति एकम् उदाहरणं क्लृप्तशिखः इति कथं पश्यामः क्लृप्तशिखः इति क्लृप्तशिखः इत्यस्य को अर्थः नियतशिखावान् इत्यर्थः नियमेन यः शिखां धरति स नियतशिखः भवति स नियतशिखावान् पुरुषः क्लृप्तशिखः इति भवति नियतशिखः यः भवति सः क्लृप्तशिखः तं यदा सम्बोधयामः हे क्लृप्तशिखः इति भवति तत्र क्लृप्तशिखः इति भवति कथम् इति चेत् तत्र गुरोरनृतो अनन्तस्यापि एकैकस्य प्राचाम् इति सूत्रं वर्तते गुरोरनृतो अनन्तस्यापि एकैकस्य प्राचाम् इति सूत्रं वर्तते तत्र प्लुतविधायकं प्रकरणमेकं वर्तते भवन्तः सर्वे तत्र अष्टाध्यायी चेत् वर्तते भवतां पार्श्वे कृपया पश्यन्तु तत् सूत्रम् अष्टाध्यायी मध्ये अष्टमाध्यायस्य द्वितीये पादे वर्तते षडशीतितमं सूत्रम् तत्र प्रकरणं वर्तते प्लुतो भवति इति तत्र प्लुतप्रकरणं विद्यते तत्र गुरोः गुरुसंज्ञकस्य किं भवति अनृतः यत् ऋकारं नास्ति तादृशस्य गुरोः अन्यत् किमपि उक्तं वा इति चेत् तत्र अनन्त्यस्य यत् अन्त्ये नास्ति तादृशस्य ऋकारस्य गुरुसंज्ञकस्य एकैकस्यापि यदि अनेके सन्ति तर्हि गुरुसंज्ञकाः वर्णाः यदि अनेके सन्ति तेषां सर्वेषामपि एकैकं कृत्वा एकैकशः किं भवति प्राचामाचार्याणां मतेन प्लुतो भवति इति सूत्रस्य अर्थः सम्बोधनविषये दूराद्धूते हयः प्रयोगे हयहयोः गुरो नृतो अनन्तस्याप्येकैकस्य प्राचाम् इति एतानि सूत्राणि तत्र उक्तानि सन्ति दूराद्धूतविषये अथवा है अथवा हे इति एतेषां शब्दानां प्रयोगे च प्लुतविधानं कृतं तत्र यदि भवति प्लुतः कुत्र भवति इति चेत् अनन्त्यस्य अन्त्यं विहाय अन्त्यं वर्णं विहाय यत् मध्ये एकेचन गुरुसंज्ञकाः वर्णाः चेत् सन्ति तेषाम् एकैकशः किं भवति प्लुतसंज्ञा भवति प्लुतं भवति तस्य एवं च क्लृप्तशिखः इत्यत्र क्लृ इति वर्तते क्लृ इति वर्णः तस्य लृवर्णस्य गुरुसंज्ञा वर्तते संयोगे गुरु इति सूत्रात् पकारतकारयोः संयोगः लृवर्णादनन्तरं वर्तते इति कृत्वा संयोगे परे ह्रस्वस्यापि गुरुसंज्ञा भवति इति कृत्वा संयोगे गुरुः इति सूत्रेण लृवर्णस्य अत्र गुरुसंज्ञा वर्तते अयं गुरुसंज्ञकः अन्त्ये अस्ति वा इति चेत् अन्त्ये नास्ति अनन्त्यः तर्हि तस्य किं भवति प्लुतं भवति तस्य प्लुतिर्भवति एवं च क्लृप्तशिखः इति भवति इदानीं प्लुतः कस्य ह्रस्वः दीर्घः प्लुतः इति एताः संज्ञाः कस्य भवति इति चेत् अचां भवति अचश्च इति सूत्रबलात् ह्रस्वदीर्घप्लुतः ऊकालः अच् ह्रस्वदीर्घप्लुतः इति सूत्रम् ह्रस्वः दीर्घः प्लुतः इति एते वर्णधर्माः केषां वर्णानाम् इति चेत् अजाम् इत्युक्तम् अच्वर्णानां भवति एताः संज्ञाः तर्हि प्लुतः इति भवति यदि लृ इति वर्णस्य
अक्षु नाम अच् प्रत्याहारे यदि पाठ एव न स्यात् तर्हि लृ इति वर्णस्य प्लुतिर्भवति वा? नैव भवति। अतः लृवर्णस्यापि अच् प्रत्याहारे यदि पठामः, लृवर्णमपि अच् प्रत्याहारे यदि चेत् पठामः तदा एव क्लृप्तशिखः इत्यत्र लृवर्णस्यापि प्लुतिर्भवति, एवं च क्लृप्तशिखः इत्यत्र इष्टं सिद्धं भवति। अरे अत्र यदि ऋकारस्य स्थाने आदिष्टोऽयं वर्णः कः? लृवर्णः खलु। ऋ इति आसीत्, कृप्तशिखा इति आसीत्, इदानीं क्लृप्तशिखा इति जातम्। कृप्त इति ऋकारस्य विधीयमानः आदेशः स किं भवति? सोऽपि तद्धर्मं लभते। ऋकारस्य यदि अच्त्वमस्ति तर्हि लृकारस्यापि तद्भवति। तर्हि तत् स्थानिवत् भावेनापि अच्त्वं वक्तुं शक्यते खलु। स्थानिवत् भावेन लृवर्णस्य ऋकारस्य यत् योऽयं धर्मः अच् धर्मः सः धर्मः लृकारेऽपि आदेष्टुं शक्यते खलु। तर्हि किमर्थम् उपदेशः इति भवति। एतत् सर्वम् अन्ते पश्यामः। तस्य एकं प्रश्नम् एतावता इदम् अवस्थितं भवति। स्थानिवद्भावेनापि ऋकारस्य स्थाने विधीयमानः लकारः सः स्थानिवद्भावेन अच् भवति वा न वा, तेनापि इष्टं सिद्धं भवति खलु इति चेत् तस्य उत्तरम् अन्ते पश्यामः। उदाहरणत्रयमपि दृष्ट्वा अन्ते पश्यामः। भवतु वा? एतद् अवगतं वा? क्लृप्तशिखः इत्यत्र लृकारस्य अच्त्वाभावे तस्य प्लुतिः नैव भवति। लृवर्णस्य प्लुतिः नैव सिद्ध्यति। एतत् कुत्र अस्ति? कृपोरोलः इति सूत्रस्य अनन्तरं वर्तते। तत्र कृपोरोलः इति सिद्धमेव। गुरोः अनृतो अनन्तस्यापि एकैकस्य प्राचामिति सूत्रस्य विषये कृपोरोलः इति सूत्रं सिद्धमेव अस्ति। इदं सूत्रं गुरो अनन्तो अनन्तस्यापि एकैकस्य प्राचामिति सूत्रं कृपोरोल इति सूत्रं पश्यत्येव। अतः तस्य विषये कृपोरोलः इति सूत्रस्य एतस्य विषये कृपोरोलः इति सूत्रस्य सिद्धत्वात् सिद्धे काण्डे वर्तमानस्य अच्कार्यस्य सिद्धये किं भवति? लृवर्णस्य यदि अत्र प्रत्याहारसूत्रे पाठः नैव क्रियते चेत् तर्हि अत्र इष्टसिद्धिर्नैव सिद्ध्यति। अतः लृवर्णस्य उपदेशः करणीयः इति एकं प्रयोजनम् उपन्यस्तम्। इदं तावत् प्लुतः अच्कार्याणि भवन्ति, नाम लत्वविधानानि यानि पराणि अच्कार्याणि तानि लृकारे यथा स्युः इत्युक्त्वा कानि पुनः तानि इति पृष्टे प्लुतः इति उक्तं। तस्य प्लुतस्य इदम् उदाहरणं क्लृप्तशिखः इति। इदानीम् अनन्तरं द्वितीयम् उदाहरणं किं वदन्ति? स्वरितः इति। स्वरितः इति अन्यद् उदाहरणं प्रदर्शयन्ति। इदं किमर्थं प्रदर्शयन्ति चेत् लृवर्णस्य उपदेशः करणीयः। लृवर्णस्य साधने प्रक्लृप्तः इति एकम् उदाहरणं। प्रक्लृप्तः इत्यत्र कृप इति धातोः किं भवति? अत्रापि स्वरविषयकः अत्र अनुवादः क्रियते। तत्र स्वरं पश्यामः। कृप इति धातुः वर्तते। स धातुः अन्तोदात्तः, धातुस्वरेण अन्तोदात्तः इत्युक्ते कृ इति इत्यत्र ऋकारः योऽयं वर्तते सः उदात्तगुणयुक्तो भवति। तदनन्तरं तस्य क्लृप् इति आदेशो भवति। नाम ऋकारस्य कृपोरोलः इति सूत्रेण लवर्णादेशे कृते क्लृप् इति भवति। तदनन्तरं क्त इति प्रत्ययः कर्मणि भवति। कर्मणि कारके क्त इति प्रत्ययः भवति। क्तप्रत्ययश्च किं भवति? आद्यातश्च इति सूत्रेण प्रत्ययस्वरेण उदात्तो भवति। इदानीं क्लृप् इति धातुः इत्यस्य क्लृप् इति लृवर्णोपदेशात् अथवा लृवर्णादेशात् पूर्वं कृप् इति आसीत्, तदा सः उदात्तः आसीत् कृ। तदनन्तरं यदा क्तप्रत्ययः कृतः सः इदानीम् उदात्तः जातः। तस्मिन् उदात्ते जाते क्लृप् इति धातोः योऽयं लृकारः सः इदानीम् अनुदात्तो भवति। अनुदात्तं पदमेकवर्जम् इति सूत्रेण। इदानीं क्लृप्तः इति रूपं तस्य भवति। क्लृप्तः इति इति शब्दस्य इति शब्दे तावत् उदात्तः कुत्र अस्ति इति चेत्
क्तप्रत्यये वर्तते। तप्रत्ययस्थः अकारः स उदात्तगुणयुक्तो भवति, क्लुप्तः इति रूपम्। क्लु इत्यत्र अनुदात्तो भवति क्लृ। क्त इति प्रत्यये तकारः, तकारोत्तरः अकारः सः उदात्तसंज्ञको भवति, क्लुप्तः इति रूपमस्ति। इदानीं क्लुप्त इति शब्दस्य प्र इति उपसर्गेण सह यदा समासं कुर्मः, कुगतिप्रादयः इति यदा समासं कुर्मः, तदा किं भवति? समासे कृते इदं नूतनं पदं, नूतनस्य विनूतनस्य समस्तपदस्य इदानीं समासे जाते इदानीं स्वरः कुत्र भवति इति चेत् समासस्य इति सूत्रं वर्तते। समासे जाते समासस्य इति सूत्रं वर्तते। समासस्य इति सूत्रं कुत्र वर्तते? कृपया पश्यन्तु, अष्टाध्यायी मध्ये षष्ठाध्यायस्य प्रथमपादस्य अन्तिमं सूत्रं, चरमं सूत्रं, समासस्य चौ समासस्य इति सूत्रं, षष्ठाध्यायस्य प्रथमपादस्य अन्तिमं सूत्रं। तत्र अन्तः, अन्तोवत्याः ईवत्याः चौ समासस्य इति सूत्रात् अन्तः इति शब्दम् अनुवर्तते, उदात्तः इति च अनुवर्तते। समासस्य अन्तिमो यो वर्णः भवति सः उदात्तगुणयुक्तो भवति इति सूत्रम्। प्रक्लृप्तः इति समस्तं पदं, प्रक्लृप्तः इति समस्तपदस्य अन्तिमो वर्णः कः? प्रक्लृप्तः इत्यत्र तकारोत्तरः अकारः, सः किं भवति? उदात्तगुणयुक्तो भवति इति। एवं च तकारोत्तरकारस्य उदात्तत्वे प्राप्ते गतिरनन्तरः इति सूत्रं वर्तते। गतिरनन्तरः इति सूत्रं वर्तते। तद् षष्ठाध्यायस्य द्वितीये पादे 49तमं सूत्रम्। तत्र किमुक्तम्? क्ते नित्यार्थे क्ते इति वर्तते तत्र अनुवृत्तिः। अष्टाध्यायी वर्तते वा भवतां पार्श्वे? यदि कोऽपि सहायं कुर्वन्तु। तत्र अष्टाध्यायी मध्ये इदं सूत्रं दर्शयन्तु। तावत् 49तमं सूत्रं, षष्ठाध्यायस्य द्वितीयपादस्य 49तमं सूत्रं लब्धं वा? गतिरनन्तरः इति सूत्रं लब्धं वा? आं महोदय, लब्धम्। तस्मात् पूर्वम्, एतस्मात् सूत्रात् पूर्वं तत्र क्ते इति वर्तते वा? पश्यन्तु, क्ते च इति वर्तते। क्ते च, तत्र क्ते इति पदम् अनुवर्तते। तस्मादपि पूर्वं कर्मणि इति किमपि वर्तते वा? पश्यन्तु, द्वितीया कर्मणि क्ते च। द्वितीया कर्मणि इति सूत्रात् कर्मणि इति पदम् अनुवर्तते, क्ते इति च पदम् अनुवर्तते, गतिरनन्तरः इति सूत्रम्। इदानीम् अनन्तरः गतिः उदात्तसंज्ञको भवति कदा? यदा कर्मणि उत्तरपदे भवति। कर्मणि यदा क्तप्रत्ययः, कर्मणि विहितः यः क्तप्रत्ययः अथवा क्तप्रत्ययान्ते उत्तरपदे परतः किं भवति? पूर्वपदस्य गतेः, गतिसंज्ञकस्य पूर्वपदस्य किं भवति? अनन्तरः योऽयं गतिः तस्य उदात्तो भवति इति। गतिः इत्यस्य को अर्थः? गतिसंज्ञकस्य प्रादीनां, प्रादयः गतिसंज्ञकाः भवन्ति। यदा ते क्रियायां युक्ताः भवन्ति ते तदा गतिसंज्ञकाश्च भवन्ति। कुगतिप्रादयः इति, सारी गतिश्च प्रादयः, उपसर्गाः क्रियायोगे गतिश्च इति सूत्रम्। एवं च गतिसंज्ञा इदानीं प्र इति शब्दस्य वर्तते। क्लुप्तः इति क्तान्तम् उत्तरपदं कीदृशम् इति चेत् कर्मणि विहितमस्ति। तत्र अयं क्तः निष्ठाप्रत्ययः कर्मणि विहितः, अतः इदम् उत्तरपदं
कर्म प्रधानभूतं तावत् तप्रत्ययान्तं पदम्। अतः कर्मणि क्तान्ते उत्तरपदे परतः अनन्तरस्य गतेः किं भवति? उदात्तो भवति इति। अतः इदानीं प्र इति शब्दस्य अकारस्य उदात्तो भवति। तस्मिन् जाते क्लृप्तः इत्यत्र विद्यमानानाम् अचां किं भवति? अनुदात्तं पदमेकवर्जम् इति सूत्रेण अनुदात्तता भवति, प्रक्लृप्तः इति भवति। एतस्य अनन्तरं प्र इत्यत्र उदात्तः वर्तते, तस्य अनन्तरं विद्यमानस्य अनुदात्तस्य स्वरितता भवति। केन सूत्रेण? उदात्तात् अनुदात्तस्य स्वरितः इति। उदात्तात् अनुदात्तस्य स्वरितः इति सूत्रेण उदात्तस्य अनन्तरं विद्यमानस्य अनुदात्तस्य स्वरितता भवति इति कारणेन क्लृ इत्यत्र योऽयं लृकारः वर्तते स इदानीं स्वरितो भवति। स्वरितात् अनन्तरं विद्यमानस्य अनुदात्तस्य एकश्रुतिर्भवति, स्वरितात् संहितायाम् अनुदात्तानाम् इति। अवगतं वा? इयं प्रक्रिया। प्र इत्यत्र समासस्य इति सूत्रं बाधित्वा गतिरनन्तरः इति सूत्रेण प्र इत्यस्य उदात्ततायां जातायां तदनन्तरं किं भवति? क्लिप्तः इति अनयोः अनुदात्तता भवति। तदनन्तरं क्लृ इत्यत्र विद्यमानस्य अनुदात्तस्य स्वरितत्वं भवति। स्वरितत्वे जाते तस्मादुत्तरस्य अनुदात्तस्य एकश्रुतिर्भवति। प्रक्लृप्तः इति रूपम्। अत्र उदात्ताद् अनुदात्तस्य स्वरितः इति सूत्रस्य सञ्चारवेलायां किं भवति? प्र इत्यत्र उदात्तः वर्तते, तदनन्तरं विद्यमानस्य क्लृ इत्यत्र विद्यमानस्य अनुदात्तस्य किं करणीयं? तस्य स्वरितत्वं करणीयम्। स्वरितत्वं कदा भवति? यदा लृ इति वर्णः अच् इति भवति। यावत्पर्यन्तं लृवर्णस्य अच्त्वं नास्ति तावत्पर्यन्तं तस्य स्वरितत्वमपि नैव शक्यते, तस्य उदात्तत्वमपि न शक्यते, अनुदात्तत्वमपि न शक्यते कर्तुं। सम्यक् परिशीलयामश्चेत् तस्य अनुदात्तता अपि नैव शक्यते। यदि लृवर्णः अक्षु न पठितः स्यात् तर्हि लृवर्णस्य अनुदात्तत्वमपि न भवति, तस्य पुनः स्वरितकरणमपि नैव शक्यते। यदि प्रक्लृप्तः इति रूपम् इष्टं चेत् तर्हि लृवर्णस्य अच् प्रत्याहारे पाठः अवश्यं करणीयः, लृवर्णस्य पाठः अवश्यं करणीयः। नो चेत् प्रक्लृप्तः इत्यत्र स्वरितत्वं नैव सिद्ध्यति इति। एवं रूपं प्रक्लृप्तः इति रूपं चेदिष्टं भवति तर्हि लृकारस्य उपदेशः अक्षु करणीयः इति कृत्वा इदमेकं स्थितम् उदाहरणम्। उदात्ताद् अनुदात्तस्य स्वरितः इति सूत्रमपि कृपोरोलः इति सूत्रस्य अनन्तरं वर्तते। अष्टमाध्यायस्य चतुर्थे पादे वर्तते इदं सूत्रम्, अतः इदं सिद्धमेव कृपोरोलः इति सूत्रस्य विषये। तो एवं च एकमुदाहरणं तावत् प्लुतस्य, द्वितीयमुदाहरणं तावत् स्वरितस्य। इदानीं तृतीयमुदाहरणं प्रदर्शयन्तु। क्लृप्तः क्लृप्तवान् इत्यत्र। क्लृप्तः क्लृप्तवान् इत्यत्र किं प्रदर्शयन्ति? अत्र क्लृप्तः इति कृपधातोः ऋकारस्य लृकारादेशः कृतः। इदानीं पकारस्य अनचिच इति सूत्रेण द्वित्वं भवति। अचः उत्तरस्य यरोद्वेवास्तः न त्वचि इति सूत्रार्थः अनचिच इति सूत्रस्य खलु। तस्य सूत्रस्य कृते कृपोरोलः इति सूत्रं सिद्धमस्ति। अतः सिद्धत्वात् अचः उत्तरस्य कृप इति धातोः लृवर्णः अच्संज्ञकः, अतः तस्मादुत्तरस्य यरः पकारस्य द्विर्वचनं भवति तकारे अनचि परतः, न तु अचि इति कृत्वा पकारस्य द्विर्वचनं भवति। क्लृप्तः क्लृप्तवान् इति रूपम्। क्लृप्तः क्लृप्तवान् इत्यत्र पकारस्य द्विर्वचनं तदा एव भवति यदा लृकारस्य अच्त्वं भवति। अचः उत्तरस्य विधीयमानः पकारस्य विधीयमानं द्विर्वचनं तदा एव भवति यदा लृकारस्यापि अच्त्वं स्थितं भवति। इदानीं
ऋलृक् इति सूत्रे यदि लृकारस्य उपदेशः नैव चेत् क्रियते तर्हि लृवर्णस्य अचित्वं नास्ति। लृवर्णस्य अचित्वाभावे अनचिच इति द्विर्वचनमपि न सिद्ध्यति। क्लुप्तः क्लुप्तवान् इति इष्टं रूपं नैव सिद्ध्यति। अतः क्लुप्तः क्लुप्तवान् इत्यत्र द्विर्वचनसिद्धये च अस्य लृवर्णस्य ऋलृक् इति सूत्रे पाठः करणीयः इति कृत्वा एतत् उदाहरणत्रयं प्रदर्शितम्। अवगतं वा? इदानीं तां शङ्कां पुनः स्मरामः। किमिति स्मरामः कुत्र ऋकारस्य स्थाने विधीयमानः लृकारः सोऽपि अच् भवति खलु इति। कृप् इति धातुः आसीत्। कृप् इति धातुः यदा कृपोरोलः इति सूत्रबलात् क्लृप् इति सञ्जायते तदा लृवर्णः तावत् लृकारदेशस्थः इति कृत्वा लृकारदेशे आदेशभूतः योजं ऋकारदेशे आदेशभूतः यः लृकारः सोऽपि स्थानिधर्मं लभते इति कृत्वा स्थानिवदादेशो न विधौ इति सूत्रबलात् अस्यापि अच्त्वम् आश्रित्य अच्कार्यं कर्तुं शक्यते खलु इति चेत् तत्र उच्यते पूर्वत्रासिद्धे न स्थानिवत्। पूर्वत्रासिद्धप्रकरणे स्थानिवत् प्रकरणं नैव प्रविशति इति एका परिभाषा वर्तते। पूर्वत्रासिद्धे न स्थानिवत् इति। अतः अस्याः परिभाषा अस्ति इति कारणेन सा परिभाषा कथमस्ति, कथम् अस्याः परिभाषायाः उत्पत्तिः भवति इत्यादि सर्वं यदा प्रसङ्गः भवति तदा स्पष्टीभवति। अत्र एतावत् पश्यामः। अत्र पूर्वत्रासिद्धे न स्थानिवत् इति परिभाषा वर्तते। यत्र पूर्वत्रासिद्धप्रकरणम् इति अस्ति खलु, पूर्वत्रासिद्धम् इति, तत्र स्थानिवत् प्रकरणं नास्ति। तस्य स्थानिवत् प्रकरणस्य तत्र सञ्चारः नैव भवति। अवगतं वा? अतः ऋवर्णस्य स्थाने विधीयमानः लृवर्णः स्थाने अच् अस्ति, अतः तस्य आदेशोऽपि अच् भवति इति कृत्वा अच्त्वं लृवर्णे आदेष्टुं न शक्यते अथवा आरोपयितुं वा न शक्यते। अतः लृवर्णस्य साक्षात् पाठः करणीयः। नो चेत् इष्टसिद्धिः एतेषु क्लुप्तः क्लुप्तवान् इत्यत्र स्वरितस्य वा अथवा प्लुतस्य वा तत्र सिद्धिर्नैव सिद्ध्यति। अतः लृवर्णोपदेशः करणीयः इति कृत्वा एतत् सर्वम् उपन्यस्तम्। अवगतं वा? महोदय, अष्टाध्याय्याम् अत्र एव एकत्र एव अस्ति वा? कृपोरोलः इत्यत्र सूत्रत्र एव अस्ति वा? रकारस्य लकारः अन्यत्रापि अस्ति वा? अन्यत्र नास्ति। कृप इति धातुः सर्वाणि क्लिप् धातु एव सन्ति। कृप धातुरेव वर्तते। इदानीं यद् भवत्या उक्तं यत् लृवर्णः केवलः कृपधातुविषयः एकः एव वा अन्येपि सन्ति वा इति, एतत् सर्वं पश्यामः। इदानीं किं भवति, शब्दस्य साधुत्वं कुत्र वर्तते, अथवा साधुशब्दः इति कस्य उच्यते? यत्र अपशब्दः न भवति स शब्दः साधुशब्दः इति। लृकारः सर्वत्र कृपधातुविषयकः एकः एव वर्तते वा अथवा अन्यत्रापि वर्तते वा इति इदानीं पृष्टं भवत्या। तद्विषयमेव पश्यामः। इदानीं ऋकारः वर्तते, सर्वत्र पश्यामः तं ऋकारं। लृकारं कुत्र कुत्र पश्यामः इति चेत् क्लृपधातुविषयकः एव इति उक्तम् अस्माभिः। क्लृपधातुविषयकः एव वा इति चेत् तथा नास्ति। कुतः इति चेत् शब्दः किमर्थं प्रयुज्यते? अर्थप्रतिपत्तये प्रयुज्यते खलु। अर्थं जानीमः इति कृत्वा शब्दं प्रयुञ्ज्महे वयं। शब्दप्रयोगः किमर्थं भवति? अर्थस्य प्रतिपत्तिर्भवति, शब्दप्रयोगात् अर्थप्रतिपत्तिर्भवति इति कृत्वा अस्माभिः शब्दस्य प्रयोगः क्रियते। अयम् अर्थप्रतिपत्तये योऽयं शब्दप्रयोगः वर्तते स अर्थप्रतिपत्तिः तावत् उभयरूपा वर्तते। एका तावत् साधुशब्देनापि अर्थस्य प्रतिपत्तिर्भवति, द्वितीयस्तावत् असाधुशब्देनापि। उदाहरणार्थं यदा वयं अन्यां भाषां प्रयुञ्ज्महे, ते सर्वे संस्कृतभाषा अपेक्षया ते सर्वे अपशब्दाः एव खलु।
अथवा गावी गोणी गोता गोपोतलिका इति एताः अथवा एते शब्दाः ये सन्ति एते शब्दाः अपि अर्थं प्रतिपादयन्ति वा न वा इति चेत् अर्थं प्रतिपादयन्ति, परन्तु असाधुशब्देन अर्थस्य प्रतिपत्तिः न स्यात्। साधुशब्देनैव तस्य प्रयोगः भवतु, शब्दप्रतिपत्तिः साधुशब्देनैव भवतु इति कृत्वा अस्माभिः शास्त्रस्य अध्ययनं क्रियते। अत्र साधुशब्दत्वम् असाधुशब्दत्वम् इति अस्माभिः इत्र चर्चा क्रियते। तत्र एकां स्थितिं पश्यामः। इदानीं एकः तावत् असाधुशब्दं प्रयुङ्क्ते। कुतः इति चेत् अशक्ति, तस्य अशक्तिः अस्ति, सम्यक् उच्चारयितुं न शक्नोति सः, अथवा सः शास्त्रं न जानाति इति वा, अथवा अन्यत् किमपि हेतुः तत्र भवति। एवञ्च अशक्तिहेतुकस्य साधुशब्दसदृशस्य शब्दस्य इदानीं ऋतकः इति प्रयोक्तव्यम् आसीत् यस्य कस्यचित् पुरुषस्य ऋतकः इति नाम अस्ति। ऋतकः इति एका बालिका वर्तते, सा कुमारी, अत्यन्तं बालिका अस्ति। सा ऋ इति वर्णम् उच्चारयितुं न शक्नोति एषा। सा किम् उक्तवती? ऋतक इति प्रयोक्तव्ये लृतक इति प्रयुक्तवती। इदानीं लृकारः लृतकः इति शब्दे अपि वर्तते। अयं शब्दः किं साधुशब्दो वा असाधुशब्दो वा इति चेत् ऋतक इति प्रयोक्तव्ये शक्तिवैकल्यात् लृतक इति प्रयुक्तवती सा बालिका। अतः स शब्दः बालिकया प्रयुक्तः शब्दः सः असाधुशब्दः एव। ऋतक इत्येव साधुशब्दः, तस्य शक्तिवैकल्यात् शक्तिः तस्य नासीत्। ऋ इति उच्चारणे तस्याः बालिकायाः शक्तिः नासीत्, अतः सा ऋतक इति प्रयोक्तव्ये लृतक इति प्रयुक्तवती। स शब्दः असाधुशब्दः। इदानीं तस्य अनुकरणं कश्चित् करोति। एषा कुमारी या अस्ति बालिका, सा बालिका ऋतक इति प्रयोक्तव्ये लृतक इति प्रयुक्तवती इति वाक्यं वदति एषः। तस्याः बालिकया उच्चारितस्य लृतक इति असाधुशब्दस्य अनुकरणं कुर्वन् वदति वाक्यम्, इयं कुमारी ऋतक इति प्रयोक्तव्ये लृतक इति प्रयुक्ते अथवा प्रयोगं करोति, लृतक इति वदति, लृतक इति आह इति। कुमारी लृतक इति आह इति। इदानीम् अनुकरणं यत् करोति, अन्यः पुरुषः बालिकया उक्तस्य लृतक इति शब्दस्य अनुकरणं करोति। इदानीम् अनुकरणस्य साधुत्वम् अस्ति वा न वा इति प्रश्नः। पश्यन्तु, अत्र अशक्तिहेतुकस्य साधुशब्दसदृशस्य शब्दस्य साधुत्वम् अस्ति वा न वा इति शङ्कायां नास्ति इत्युक्तम्। यदि कश्चित् पुरुषः शक्तिवैकल्यात् शब्दप्रयोगं यथा करणीयं, साधुशब्दस्य प्रयोगः यथा स्यात् तथा अकृत्वा तत् सादृश्यं किमपि अन्यत् शब्दं वदति चेत् तर्हि तस्य शब्दस्य साधुत्वम् अस्ति वा न वा इति चेत् नास्ति इत्युक्तं सिद्धान्तः। परन्तु तादृशस्यैव एतादृशस्य असाधुशब्दस्य हि यदि अनुकरणं क्रियते तस्य साधुत्वम् अस्ति वा न वा इति चेत् तस्य अस्ति इति सिद्धः। कुतः इति चेत् अनुकरणस्य अनुकार्यम् अर्थो भवति। अनुकरणं यत् करोति, उदाहरणार्थं यदा अत्रैव उदाहरणं दृष्टम् अस्माभिः, एका बालिका ऋतक इति प्रयोक्तव्ये लृतक इति अनुकरणं यत् भवति तत् सर्वदा साधु एव भवति। कुतः इति चेत् तत् अनुकरणम् इति यत् पदं भवति, अनुकरणपदस्य अनुकार्यपदम् अर्थो भवति। अतः सर्वदा सार्थकं पदं भवति, तत् सर्वदा साधु एव भवति इति सिद्धान्तः। अनुकरणं सदा साधु भवति। इदानीं बालिकया यत् प्रयुक्तं लृतक इति पदं तत्तु असाधु। कुतः? शक्तिवैकल्यात्
ऋतकः इति प्रयोक्तव्यम् आसीत्। सा अशक्त्या किम् उक्तवती? सा लृतका इति उक्तवती। लृतक इति उक्तवती। एतस्य लृतक इति बालकया उच्चारितस्य लृतक इति शब्दस्य यदि कश्चित् पुरुषः पुनः अनुकरणं करोति, इयं बालिका ऋतक इति प्रयोक्तव्ये लृतक इत्याह इति। इदानीं लृतक इत्याह इति वाक्ये तावत् लृतक इति पदस्य साधुत्वम् अस्ति वा न वा इति चेत् अस्ति। कुतः? अस्य अनुकरणत्वात्। अनुकरणमिदं पदम्, अनुकरणपदस्य सदा साधुत्वं भवति इति। इदानीम् अनुकरणपदे यदि लृकारश्चेत् वर्तते, इदानीं पृष्टं भवद्भिः किं लृवर्णः केवलं कृपधातुविषयकः एव भवति वा अन्यत्रापि लृकारः सन्ति वा इति चेत् एतेषु स्थलेषु लृकारः विद्यमानः वर्तते लोके। लृकारः दृश्यते लोके अनुकरणे। तत्र लृकारस्य अच्त्वम् अपेक्षितं। तत्सिद्धये इदं सर्वं करणीयं भवति। पश्यामः एकवारं। लृकारोपदेशसमर्थनपरः अपरः हेतुः किम् इति अशक्तिज अनुकरण साधुत्वम्। एतत् सर्वं अत्र यदि यच्च अशक्तिजम् असाधुशब्दरूपम् अशक्तिजम् यत् शक्त्या उत्पन्नं नास्ति, अशक्त्या उत्पन्नम्, अतः अशक्तिजम्। अशक्तिजम् असाधुशब्दरूपं तद् अनुकरणस्यापि तस्य यदा अनुकरणं क्रियते तस्य अनुकरणस्य साधुत्वम् इष्यते। तत्स्थस्यापि लृकारस्य अच्कार्यप्रतिपत्त्यर्थं लृकारोपदेशः क्रियते इति लृकारोपदेशं समर्थयन्ति। इदानीं लृकारोपदेशः केवलं सिद्धकाण्डे विद्यमानस्य कार्यत्रयस्य सिद्धये इत्येव न, अपि तु यदा अनुकरणं क्रियते लृकारस्य अन्येन केनचित् उच्चारितस्य लकारस्य यदा अनुकरणं क्रियते तत्र अनुकृतस्य लृकारस्य अच्त्वम् इष्टं भवति। तत् सिद्धये लृकारोपदेशः करणीयः इति अतः उक्तं। तत्स्थस्यापि लृकारस्य अच्कार्यप्रतिपत्त्यर्थं लृकारोपदेशः क्रियते। ऋतकः इति प्रयोक्तव्ये शक्तिवैकल्यात् कुमारी लृतकः इति प्रयुङ्क्ते। तदन्यः अनुकरोति तदा किम् उच्चारयति सः? कुमारलृतक इत्याह इति। कुमारलृतक इत्याह इत्यत्र किं जातमस्ति? कुमारी लृतक इत्याह इति वाक्यं। कुमारी इत्यत्र ईकारस्य यणादेशः क्रियते। यणादेशः कदा भवति? इको यणचि इति सूत्रं यदा सञ्चरति तदा भवति। इको यणचि इति सूत्रस्य विषये यणादेशस्य निमित्तं किमस्ति? अज् एव निमित्तम्। अचि परतः इकः स्थाने यणादेशो भवति। अज्निमित्तकस्य यणादेशस्य अत्र इष्टमस्ति, नाम यणादेशम् अत्र इष्टमस्ति। अत्र यणादेशं तावत् जनाः इष्यन्ते। एवं च अत्र यकारे यणादेशः तदा एव भवति यदा लृतक इति पदस्य लृकारस्य अच्त्वं साधितं भवति। यावत्पर्यन्तं लृतक इति शब्दस्य योऽयं लृकारः तस्य अच्त्वं न साधितं भवति तावत्पर्यन्तं कुमारी इत्यत्र ईकारस्य यणादेशः नैव सिद्ध्यति। अतः तत्सिद्धये कुमारलृतक इत्याह इत्यत्र यणादेशसिद्धये एतादृशस्यापि लृकारस्य कृपोरोलः इत्यस्य विषयः एव नास्ति। अत्र कृपोरोल इति विषयम् अस्पृष्ट्वा अपि लृकारस्य उपदेशे लृकारोपदेशे प्रयोजनम् उच्यते। एकं निमिषम्। समागतः वा? कृपोरोल इति सूत्रम् अस्पृष्ट्वा अपि कृपोरोलः इति विषयं त्यक्त्वा अपि लृकारोपदेशस्य प्रयोजनम् अस्ति। एतदर्थं कुमारलृतक इत्याह अनुकरणादिषु लृकारस्य अच्त्वं यथा स्यात् इत्येवमर्थं लृक् इति सूत्रे लृकारस्य उपदेशः कृतः इति एतत् सर्वम् अस्य सूत्रस्य विषयम्।
एते अयं विषयः लृकारोपदेशं समर्थयति। अवगतं वा? इदानीं मूलग्रन्थे नास्ति, परन्तु व्याख्याने वर्तते एतत् सर्वम्। इदानीं लृकारोपदेशस्य अन्यप्रयोजनं निरासः। लृकारोपदेशः करणीयः कुतः इति प्रश्नः। लृकारोपदेशस्य सत्त्वे गम लृ स्त्रिप् लृ इति धातुर्वर्तते। गम लृ गतौ, गम लृ स्त्रिप् लृ गतौ इति। गम लृ स्त्रिप् लृ इति धातुर्वर्तते। गम लृ स्त्रिप् लृ इति धातु मध्ये अन्तिमो वर्णः कः? लृवर्णः। तस्य गम इति रूपम् इति धातोः चेदिष्टं तर्हि लृकारस्य इत्संज्ञा करणीया खलु। गमलृ इत्यत्र लृकारस्य यावत्पर्यन्तम् इत्संज्ञा न क्रियते तावत्पर्यन्तं गम् इति रूपं न अवशिष्यते। अतः लृवर्णस्य इत्संज्ञा करणीया भवति। सृपलृ इत्यत्रापि लृकारस्य इत्संज्ञा अपेक्षिता वर्तते। इत्संज्ञा तदा एव भवति यदा लृ इति वर्णस्य अच्त्वं भवति। उपदेशे अच् अनुनासिकः इत् इति सूत्रम्। तो एवं च यावत्पर्यन्तं गमलृ इत्यस्य अच्त्वं न भवति, अच् इति संज्ञा न भवति, तावत्पर्यन्तं तस्य इत्संज्ञा न सिद्ध्यति। इत्संज्ञाभावे लोपोऽपि न भवति। तर्हि गम् इति धातुः न भवत्येव। गमलृ इति उपदिष्टं भवद्भिः, तत् गमलृ इत्येव तिष्ठति यदि लृकारस्य अच्त्वं न स्यात् तर्हि। अतः गमलृ इत्यत्र लृकारस्य इत्संज्ञा सिद्धये अच्त्वं भवेत्। अतः लृकारोपदेशे इदमपि प्रयोजनम्, इत्संज्ञापि प्रयोजनम् इत्युक्तम्। इत्संज्ञाकरणमपि लृकारोपदेशे प्रयोजनम् इति येन केनचित् उक्तम्। किमर्थं लृकारोपदेशः नाम किमर्थं लृ इति वर्णस्य इत्संज्ञा क्रियते? अन्येन वर्णेनापि तत् सिद्ध्यते वा? अन्यद्वर्णं लृवर्णाभावे अकारं वा गम इति रूपं वा अथवा गमि इति रूपं वा गमु इति रूपं वा एवमपि उपदेष्टुं शक्यते खलु। धातुपाठे गमलृ इति लृकारस्य किमर्थम् इत्संज्ञां कुर्वन्ति? किं प्रयोजनं तस्य लृदित् धातोः किं प्रयोजनम्? अथवा लृकारः इति चेत् भवति तर्हि तस्य किं प्रयोजनम् इति चेत् उषादिद्युताल् लृदितः परस्मैपदेषु इति सूत्रं वर्तते। अष्टाध्यायी भवति वा सर्वेभ्यः सर्वेषां पार्श्वे? तत्र कृपया पश्यन्तु, तृतीयाध्यायस्य प्रथमे पादे एकं सूत्रं वर्तते, उषादि द्युतादि लृदितः परस्मैपदेषु इति। उषादि द्युतादि लृदितः परस्मैपदेषु इति एकं सूत्रं वर्तते। कुत्र? श्लौचिङ्गिन लुङि च्लिलुङि च्लेः सिच् शल इकुपधाजनिटक् सह श्लिश आलिङ्गने इत्यस्मिन् प्रकरणे 50तमं सूत्रं पश्यन्तु। 50 लब्धं वा? आम्। तत्र प्रकरणं वर्तते किमिति? अङ् प्रत्ययः अङ् प्रत्ययं विधीयते। तत्र कस्य स्थाने अङ् प्रत्ययः विधीयते? सिच् इत्यस्य स्थाने, नाम च्लि इति स्थाने। च्लेः सिच् इति सूत्रं वर्तते, उपरि पश्यन्तु। तत्र च्लिलुङि च्लेः सिच् इति सूत्रं वर्तते। दृष्टं वा? आम् आम्। च्लिलुङि च्लेः सिच् इति सूत्रं वर्तते। लुङि प्रत्यये परतः लुङ्लकारे परतः किं भवति? च्लि इति प्रत्ययः भवति इत्युक्तम्। धातोः परः लुङि प्रत्यये च परतः मध्ये किं भवति? च्लि इति प्रत्ययो भवति। तस्य च्लेः स्थाने सिच् इति आदेशः भवति। च्लेः सिच्। लुङ्लकारे वयं सर्वे किं वदामः? सिच् प्रत्ययः सिच् प्रत्ययः इति वदामः। सिच् इति प्रत्ययः तावत् आदेशभूतः अस्ति। वस्तुस्थित्या तत्र च्लि इति प्रत्ययः विकरणः। तस्य च्लि इत्यस्य स्थाने सिच् इति आदेशः क्रियते। यदि धातुः लृदित् भवति, पुषादि द्युतादि लृदितः, एतेभ्यः धातुभ्यः पुषादि गणपठितेभ्यः धातुभ्यः द्युतादि गणपठितेभ्यः धातुभ्यः लृदिभ्यश्च धातुभ्यः किं भवति? च्लेः स्थाने अङ् इति आदेशो भवति।
पुषादि द्युतादि लृदितः कदा परस्मैपदेषु परस्मैपदपरे लुङि परतः किं भवति सॉरी परस्मैपदे परे परस्मैपदपरे किं भवति धातोः लृदिभ्यः धातुभ्यः किं भवति अङ् इति आदेशः भवति एवं गम इति धातोः लुङ् लकारे किं रूपम् गम इति धातोः लुङ् लकारे किं रूपम् अगमत् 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 इति रूपम् अडागमः गम धातुः मध्ये सिच् प्रत्ययस्य स्थाने सिजादेशस्य स्थाने अङ् इति आदेशः अकारः अगम अत् अगमत् इति रूपम् एवं च यदा लृदित् भवति धातुः तदा एव एतत् सर्वं सिद्ध्यति अङ् प्रत्ययः कदा सिद्ध्यति यदा अयं धातुः लृदित् भवति लृकारः इति कदा भवति यदा लृ इति वर्णस्य अच् इति संज्ञा भवति अच् इति संज्ञा कदा भवति यदा ऋलृक् इति सूत्रे लृकारस्य उपदेशः क्रियते एवं च लृकारोपदेशः अच् प्रत्याहारे पठनीयः लृकारस्य उपदेशः करणीयः तत्र निर्वर्णः यावत् पर्यन्तं लृकारस्य उपदेशनं तत्र न क्रियते लृलृक् इति सूत्रे न क्रियते तावत् पर्यन्तं तस्य अच्त्वं न भवति अच्त्वभावे गमलृ इति धातोः लृकारस्य इत्संज्ञापि न भवति इत्संज्ञाभावे अगमत् इति रूपं न सिद्ध्यति कुशादिद्युतादि लृदितः इति न वक्तुं शक्यते अतः एतदपि प्रयोजनम् अस्ति खलु किमर्थम् एतस्य उपन्यासः नैव कृतः वृत्तिकारेण इति व्याख्याने वर्तते इदम् स्वारस्यकं व्याख्यानमिति कृत्वा मया अस्य उद्धरणम् उल्लेखः अत्र कृतः दृष्टम् अवगतं वा शङ्का अवगता वा लृकारोपदेश प्रयोजन निरूपणावसरे भवद्भिः प्लुतः स्वरितः अन्यत् दुर्वचनम् इति उदाहरणत्रयमेव प्रदर्शितम् अङ् प्रत्ययः अपि प्रयोजनाय भवति खलु किमर्थं तस्य उपन्यासः वृत्तिकारेण न कृतः इति वृत्तिकारम् आक्षिपति व्याख्याकारः न्यासे वर्तते इदं पदमञ्जरी न्यासः इति व्याख्याद्वयं वर्तते काशिकावृत्तेः तत्र न्यासे इदं सर्वं निरूपितं वर्तते तत् स्वारस्यकमासीत् इति कृत्वा मया अत्र उल्लेखः कृतः तस्य समाधानं किमस्ति वृत्तिकारः किमर्थम् एतस्य उपेक्षा एतस्य उदाहरणस्य इत्संज्ञारूपस्य उदाहरणस्य प्रयोजनस्य तावत् अनादरः कृतः वृत्तिकारेण इति तेनैव समाधानमपि दत्तं किमिति एवं लृदित् वर्णे लृदित् धातुभ्यः अङ् विधीयते यदि एतदेव प्रयोजनम् अस्ति चेत् तर्हि लृदिभ्यः अङ्गविधानसामर्थ्यादेव लृ इति वर्णस्य इत्संज्ञापि भवति इति वक्तुं शक्यते विधानसामर्थ्यम् इति किमपि अस्ति अत्र एव प्रकरणे अत्र इरितो वा इति सूत्रं वर्तते पश्यन्तु अङ् प्रत्ययः वर्तते खलु कुशादिद्युतादि लृदितः परस्मैपदेषु सर्तिशास्त्यर्तिभ्यश्च तदनन्तरम् इरितो वा इति सूत्रं वर्तते दृष्टं वा आं महोदय इरितो वा इति सूत्रं वर्तते इरितो वा सूत्रस्य को अर्थः इर् इत्यस्य भवति इर् इत्यस्य भवति तेभ्यः धातुभ्यः अपि किं भवति अङ् इति प्रत्ययो भवति इति उदाहरणार्थं द्युतिर् इति द्युतिर्दीप्तौ इति धातुः द्युतिर्दीप्तौ इति धातोः इर् इति योजं वर्तते द्युतिर् तस्य इकारस्य रेफस्य च युगपत् इत्संज्ञा भवति इदानीम् इत्संज्ञाविधायकं शास्त्रं भवन्तः जानन्ति एव कुत्र अस्ति इदम् इर् क्षम्यताम् इत्संज्ञाविधायकं प्रकरणं कुत्र अस्ति प्रथमाध्यायस्य तृतीये पादे वर्तते प्रथमाध्यायस्य तृतीये पादे एकं आदिमं सूत्रं तावत् भूवादयो धातवः तदनन्तरम् उपदेशे अच अनुनासिकः इति सूत्रम् आरभति कृपया पश्यन्तु तत्र प्रथमाध्यायस्य तृतीये पादे
अत्र अज्वर्णानां लोपः उक्तः, हल्वर्णानां लोपः उक्तः, इत्संज्ञा उक्ता तावत् हलन्त्यम् इति सूत्रेण। अझल् समुदायरूपस्यापि इत्संज्ञा उक्ता, कुत्र आदरी टुडवः इत्यत्र ई टु डु इति अच् हल् समुदायस्यापि इत्संज्ञा उक्ता। परन्तु तस्मिन् प्रकरणे इर् इति समुदायस्य, अच् हल् समुदायस्य इत्संज्ञा नैव उक्ता अस्ति। अष्टाध्यायी मध्ये पश्यन्तु कृपया। उपदेशे अच अनुनासिकः इत् हलन्त्यं न विभक्तो तुस्माः आदरी टुडवः शः प्रत्ययस्य चुटु लशक्व तद्धिते तस्य लोपः इति एतावत् पर्यन्तं नाम एतानि सूत्राणि तावत् इत्संज्ञा विधायकानि सूत्राणि तावत् तस्य लोपमपि अन्ते इत्संज्ञायाः लोपमपि विधीयते। एतत् सर्वम् इत्संज्ञा प्रकरणम्। उपदेशे अच अनुनासिक इत् हलन्त्यं न विभक्तौ तुस्माः आदरी टुडवः शः प्रत्ययस्य चुटु लशक्व तद्धिते तस्य लोपः। एतेषु सूत्रेषु कुत्रापि इर् इत्यस्य इत्संज्ञा भवति इत्युक्तं वा? नोक्तम्। अतः किं करणीयम्? इ इत्यस्य पृथगित्संज्ञा अथवा ऋ इत्यस्य पृथगित्संज्ञा एवं करणीयं भवति। द्युतिर्दीप्तौ इत्यत्र धातोः इकारस्य रेफस्य च यदि इत्संज्ञा चेत् इष्टा तर्हि कथं साधनीयम्? इकारस्य उपदेशे अच अनुनासिक इति सूत्रेण इत्संज्ञा करणीया। रेफस्य द्युतिर् इति रेफस्य अन्तिमस्य रेफस्य हलन्त्यम् इति सूत्रेण। एवं कृते इदित् ऋत् च भवति, इर्रित् इति न भवति खलु। अयं धातुः इदित् इति वक्तुं शक्यते, ऋत् इत्यपि वक्तुं शक्यते, परन्तु इर् इति वक्तुं शक्यते वा? समुदायस्य इत्संज्ञा उक्ता वा? समुदायस्य इत्संज्ञा नोक्ता। अतः इर् इति वक्तुं न शक्यते, इर् इत् इति वक्तुं न शक्यते। तथापि इर् इति विधानमेव नास्ति, इर् इत्यस्य इत्संज्ञायाः विधानमेव नास्ति। तथा अपि सूत्रकारेण अङ्विधायकप्रकरणे इरितो वा इति सूत्रं शास्ति। इरितो वा इति सूत्रं रचयति। तत्र किं वदति सः? इर् इत् यस्य धातोः भवति तेभ्यः धातुभ्यः उत्तरः तावत् अङ् इति प्रत्ययो भवति, तस्य अनन्तरम् अङ् इति प्रत्ययो भवति इति इरितो वा इति सूत्रं शास्ति। तेन किं ज्ञायते? इर् इत्यभ्यः धातुभ्यः अङ्विधानसामर्थ्यात् इर् इति समुदायस्यैव इति संज्ञापि अस्ति इति अङ्विधायक इरितो वा इति सूत्रबलात् ज्ञायते। इदं विधानसामर्थ्यम् इति उच्यते। इरित्भ्यः धातुभ्यः अङ्विधानसामर्थ्यात् विधानरूपसामर्थ्यात् इर् इति संज्ञा, इर् इत्यस्य इत् संज्ञा अस्ति, इर् इत्यस्य इत् संज्ञा अस्ति इति अवगन्तुं शक्यते विधानसामर्थ्यात्। एवमेव लृदित् इति उच्यते। लृदित् इति उच्यते कुशादिद्युतादि लृदितः परस्मैपदेषु इति उच्यते। अत्र लृ इति वर्णस्य सूत्रे पाठः नास्ति इति मन्यामः। कुत्र मन्यामः? कुत्र? लृक् इति सूत्रे लृवर्णस्य पाठः नास्ति। तर्हि गम लृ सृप् लृ इत्यत्र लृकारस्य अच्त्वाभावात् किं न भवति? उपदेशे अच अनुनासिक इति सूत्रस्य सञ्चारोपे नैव भवति। गम लृ इत्यत्र लृकारः तदवस्था एव तिष्ठते। परन्तु लृदिभ्यः धातुभ्यः अङ् भवति इति वचनसामर्थ्यात् किमस्ति तस्य? यथा इरित्भ्यः धातुभ्यः अङ् भवति इति वचनसामर्थ्यात् इर् इति समुदायस्य इत्संज्ञा भवति, एवं लृ इति वर्णस्यापि इत्संज्ञा वचनसामर्थ्यात् भवति। वचनसामर्थ्यादेव इत्संज्ञा सिद्ध्यति, तस्य अच्त्वम् अपेक्षितं नास्ति। अतः अत्र वृत्तिकारेण गमलृ सृपलृ इत्यादिषु स्थलेषु लृवर्णस्यापि इत्संज्ञा यथा स्यात् इति इदमपि प्रयोजनाय तिष्ठति इति प्रयोजनरूपेण अस्य उपन्यासः नैव कृतः। अङ् सिद्धिः तावत्
वचनसामर्थ्यात् भवति। गम्लृ सृपुलृ इत्युक्तं लृवर्णस्य इत्संज्ञा नास्ति, तथापि लृदित् इति वदति सूत्रकारः। लृदिद्भ्यः धातुभ्यः अङ् भवति इति, अतः लृदिद्भ्यः धातुभ्यः अङ् भवति इति अङ्विधानसामर्थ्यात् लृ इति वर्णस्य इत्संज्ञापि स्वयं भवति तेनैव। अवगतं वा? किन्तु महोदय अतः इरितः इत्संज्ञावाच्य इति वार्तिकम् अस्ति खलु, तत् इदं वार्तिकं मास्तु इत्येव उक्तं भाष्यकारेण, वचनसामर्थ्यात् भवति इति। भाष्यकारेण इरितः इर् इत्यस्य इत्संज्ञा वक्तव्या इति यदस्ति तत् मास्तु इति भाष्यकारेण तत् प्रत्याख्यातं वार्तिकम्। अतः लृ इत्यस्यापि वर्णस्य इत्संज्ञा अथवा वार्तिकेनापि कर्तुं शक्यते अथवा विधानसामर्थ्यात्। इर् इति सूत्रं नास्ति, नाम इर् इत्यस्य इत्संज्ञाविधायकं सूत्रं नास्ति, तथापि इरितो वा इति सूत्रं करोति। तेन ज्ञायते इर् इत्यस्य समुदायस्य अनेनैव सूत्रेण इत्संज्ञापि भवति, तस्मात् अङ् प्रत्ययविधानमपि भवति इति। एवमेव लृ इति वर्णस्य इत्संज्ञा नोक्ता, लृ इति वर्णस्य पाठ एव नोक्ता अच् प्रत्याहारे, तथापि लृदित् इति वदति इति कृत्वा तर्हि किं सिद्ध्यति? इत्संज्ञा भवति लृकारस्य। कथम्? अनेनैव सूत्रेण लृ इति वर्ण लृदिद्भ्यः धातुभ्यः अङ् भवति इति विधानसामर्थ्यादेव तस्य लृ इति वर्णस्य इत्संज्ञापि सिद्ध्यति। अतः अच्पाठः अपेक्षितः, लृवर्णस्य अक्षुपाठः अपेक्षितः इति नियमः नास्ति। अतः एतत् प्रयोजनाय न भवति। अन्यत् प्रयोजनम् इति कल्पितं तत् नास्ति। वृत्तिकारेण यत् प्रयोजनम् उक्तं, प्रयोजनत्रयम् उक्तं, तदेव सिद्धान्तं प्रयोजनम्। अवगतं वा? अवगतं वा? परन्तु क्लिष्टम् अस्ति, कष्टमस्ति, विषयः क्लिष्टमस्ति। शास्त्रम् एवमेव अस्ति। उद्ग्रन्थं यदा गच्छामः तर्हि उद्ग्रन्थविषये अयं क्रमः भवति। उद्ग्रन्थेषु ऊर्ध्वमूर्ध्वं यदा पश्यामः तर्हि आदौ तावत् व्याकरणं सरलं भवति, सरलं दृश्यते, सरलं नास्ति तत् सरलमेव दृश्यते। इको एणचि इति सूत्रं पश्यामः, इचो यवायवा इति सूत्रं पश्यामः, दृष्ट्वा किं चिन्तयामः? अरे व्याकरणं सुलभम् अस्ति, इकारस्य स्थाने यकारादेशः सुलभमस्ति इति। अग्रे अग्रे यदा चलामस्तर्हि शास्त्रे तदा एतत् सर्वं भवति स्वरूपं वर्षयति। अस्माकं गुरुचरणाः एवम् उक्तवन्तः पूर्वं, व्याकरणं यदस्ति तद् गोमुखव्याघ्रः इति। मुखं तावत् गोः, अन्ते कः अस्ति इति चेत् व्याघ्रः तिष्ठति, सिंहः वर्तते अन्ते, व्याघ्रः तिष्ठति अन्ते। मुखं तस्य गोरूपम् अस्ति, तत् दर्शयति अहम् इको एणचि रूपमस्मि, अहम् एचो यवायवः इति रूपमस्मि, मम रूपम् एवमेव अस्ति, अत्यन्तं सरलमस्ति इदं शास्त्रम्, आगच्छन्तु आगच्छन्तु इति आह्वयति। अनेन जाले वयं सर्वे पतिताः भवामः। ओहो, इदम् अत्यन्तं सरलं शास्त्रं पश्यामः इति कृत्वा यदा अन्तः प्रविष्टः भवामः तर्हि सः व्याघ्रः अस्मान् खादति। तर्कशास्त्रं तावत् तथा नास्ति। तत्र सिंहमुखगौः इति तस्य उदाहरणं, नाम ते एवं व्याख्यानं कृतवन्तः। तर्कशास्त्रं तथा नास्ति, न्यायशास्त्रं तथा नास्ति। आदौ अवच्छेदकावच्छिन्न एतत् सर्वं तावत् कठोरं पदं भवति तत् वाक्येषु। एतत् दृष्ट्वा वयं भीताः भवामः, अरे अत्र तु अत्यन्तं प्रवेशस्य एव अवकाशः नास्ति इति। व्याघ्रं मुखं तस्य, परन्तु अन्ते गौः। एकवारं यदि तस्य सरणिः, न्यायभाषायाः या सरणिः वर्तते अथवा चिन्तनस्य सरणिं यदि चेत् अवगच्छामः तर्हि तत्र अत्यन्तं सरलं भवति प्रवेशः। प्रवेशे क्लेशः भवति, तदनन्तरं क्लेशः नास्ति तर्कादिषु। परन्तु व्याकरणशास्त्रे प्रवेशः सुलभः, अनन्तरमेव वयम् आगतवन्तः। एवमेव। अतः त्याज्यः इति नास्ति, एवं प्रविष्टाः। प्रारब्धस्य अन्तगमनं द्वितीयं बुद्धिलक्षणं।
इण्ट्रेस्टिङ्ग् अस्ति परन्तु एवम् एवं भवतु। महोदय एवं च ऋलृक् इति सूत्रं पुनः एकवारम् आलोडयामः। तत्र ऋलृक् इति सूत्रे लृवर्णस्य किं प्रयोजनं उपदेशे किं प्रयोजनमस्ति किं प्रयोजनं नास्ति सर्वं चर्चितम् अत्र अस्मिन् सूत्रे विशदेन। अवगतं वा? इदं प्रयोजनम् अस्ति प्लुतः स्वरितः अन्यच्च दुर्वचनम्। एतत् त्रीणि प्रयोजनानि सन्ति। अतः ऋलृक् इति सूत्रे लृकारस्य उपदेशः अवश्यं करणीयः इति। अवगतं वा? अवगतं महोदय। अस्तु प्रष्टव्यं यत्किमपि चेदस्ति तर्हि कृपया एकः प्रश्नः अवशिष्यते। हा अत्र प्रक्लृप्तपदस्य प्रक्रियाम् अधिकृत्य उदात्ताद् अनुदात्तस्य स्वरितः इति असिद्धशास्त्र सूत्रेण अनुदात्तस्य स्वरितत्वं भवति। सत्यम्। एवं तर्हि स्वरिता संहितायाम् अनुदात्तानाम् इति प्रथमाध्यायस्य सूत्रस्य कथं प्रवर्तनं भवति? स्वरिता संहितायाम् अनुदात्तानाम् इत्यस्य वा? स्वरिता संहितायाम् अनुदात्तानाम् इत्यस्य अनेन सूत्रेण यदा स्वरितत्वं भवति तस्य अनन्तरम् एकश्रुतिः कथम् इति प्रश्नः। तस्य सत्यं सत्यम् अवगतम्। एकवारं यदा उदात्ताद् अनुदात्तस्य स्वरितः इति स्वरितत्वं भवति तत् असिद्धकाण्डे वर्तते। तस्य असिद्धत्वात् स्वरितत्वमेव नास्ति। यदा स्वरितत्वमेव नास्ति तर्हि एकश्रुतिः कथम् इति भवतां प्रश्नः। तर्हि तस्य सिद्धत्वं वक्तव्यम् इति वार्तिकं वर्तते तत्र। तत्र वक्तव्यं भवति इदं स्वरिता संहितायाम् अनुदात्तानाम् इति इति सूत्रे एकं वार्तिकम् उक्तं यत् असिद्धकाण्डे यत् पठितं सूत्रम् इदं यत् उदात्ताद् अनुदात्तस्य स्वरितः इति तस्य सिद्धत्वं वक्तव्यम् इति तत्र वार्तिकं वर्तते। तस्य वार्तिकस्य बलेनैव एतत् सिद्ध्यति। नो चेत् यथा भवद्भिः उक्तं तत् तथा अस्ति, असिद्धं भवति। स्वरितस्य असिद्धत्वात् एकश्रुतिरपि नैव सिद्ध्यति इति। प्रष्टव्यं किमपि अस्ति वा अन्यत्? महोदय, सर्वेषाम् अचां प्रयोजनं चर्चितं वा? किमर्थं सर्वेषाम् अचां वा? न, एतावता सर्वम् उक्तं। सर्वत्र अचां तावत् प्रयोजनानि सन्ति एव। अकारस्य प्रयोजनमस्ति, इकारस्य प्रयोजनमस्ति, उकारस्य प्रयोजनमस्ति, ऋकारस्यापि प्रयोजनमस्ति, एकारस्य, ऐकारस्य, ओकारस्य, औकारस्य च सर्वेषाम् अचां प्रयोजनमस्ति। कुतः? एतेषां प्रयोगबाहुल्यात् बहुत्र एतेषां वर्णानां प्रयोगः दृश्यते। अतः तेषाम् उपदेशः अवश्यं करणीयः। परन्तु लृकारम् अधिकृत्य एतावत् या चर्चा कृता, एतावती चर्चा या कृता, सा किमर्थम् इति चेत् लृकारः बहुत्र न श्रूयते। लृकारः तावत् केवले कृपधातुमध्ये एव तस्य श्रवणं भवति। बहुत्र लृ इति वर्णस्य प्रयोगः बहुत्र नास्ति। बहुत्र चेत् नास्ति तर्हि एकधातुविषयकस्य लृकारस्य अच् इति भवति इति कृत्वा किमर्थम् उपदेशं कुर्वन्ति? तत्र यद्यदपेक्षितं तत् सर्वं तदर्थमेकमेकं सूत्रं रचयन्तु। उदाहरणार्थम् अतिथेर्यः इति सूत्रं वर्तते। अतिथेर्यः इति सूत्रम् एकं वर्तते। श्रुतं स्यात् आतिथ्यं करोति इति। श्रुतं वा इदं पदम्? आतिथ्यम्। आतिथ्यं पदं श्रुतं किन्तु सूत्रं न श्रुतम्। आतिथ्यम् इति वर्तते। आतिथ्यम् इति शब्दस्य को अर्थः? अतिथेः इदम् इति आतिथ्यम्। अथवा तस्य इदम् अथवा तदर्हति इति सूत्रं स्यात्। तदर्हति अथवा तस्मै हितम् इति वा किमपि प्रकरणं वर्तते। तत्र अतिथेर्यः इति सूत्रं वर्तते। तत्र आतिथ्यम् इति एकस्य शब्दस्य निष्पत्तये एकं सूत्रं रचितं सूत्रकारेण।
आतिथ्यम् इति शब्दस्य सिद्धये इति एकस्यैव शब्दस्य सिद्धये किं कृतं सूत्रकारेण अतिथेर्यः इति एकं सूत्रं रचितं सूत्रकारेण। एवमेव कृपधातुविषयकः एव लृकारः। तर्हि तद्विषये एव एकं सूत्रं रचयन्तु। क्लृप् इति धातुर्भवति अथवा क्लृप् इति तस्य रूपं भवति, तस्य अच्कार्याणि भवन्ति इति एवं कृत्वा किमपि वार्तिकं वा अथवा किमपि सूत्रं वा उक्त्वा तत्रैव साधयन्तु। कृपधातुविषये लृकारं तथा साधयन्तु। किमर्थम् अच् इति महान् वर्णविषये एकं नूतनं वर्णं स्थापयन्ति? वर्णरूपेण स्थापनं प्रयोजनाय न भवति यदि तस्य एकत्रैव दृश्यते प्रयोगः। कृपधातुविषये एव यदि लृवर्णस्य प्रयोगः दृश्यते तर्हि महान् प्रयोगविषयकाणां मध्ये अकार इकार उकारादीनां मध्ये लृवर्णस्य प्रयोगः तथा नास्ति। नाम तुल्यजातीयानाम् एकत्र उपन्यासः भवति। अ इति अयं वर्णः बहुत्र श्रूयते, अस्तु। इ इति वर्णः बहुत्र श्रूयते, अस्तु। उकारः तथैव अस्ति, ऋकारोपि तथैव एकारः ऐकारः ओकारः औकारः इति एते सर्वेपि वर्णाः बहुत्र प्रयोगविषयकाः। एतेषां मध्ये लृ इति एकः वर्णः वर्तते, सः एकस्मिन्नेव धातौ दृश्यते, एकधातुविषयकः। अतः भिन्नजातीयकानां भिन्न सजातीयानां मध्ये भिन्नजातीयकस्य एकस्य वर्णस्य उपदेशः तावत् असम्बद्धं भवति। किमर्थम् अत्र अस्य वर्णस्य उपदेशः इति कृत्वा एतत् सर्वं चर्चितम् एतैः। धन्यवादः। एवम्। अन्यत् किमपि प्रष्टव्यमस्ति वा? आगामिनि बुधवासरे पाठम् अनुवर्तयामः। एवं यौच् इति सूत्रं सर्वं तत्र पश्यामः। भवतु वा?